त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःख क्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःख क्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःख क्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःख क्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःख क्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःख क्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःख क्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःख क्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःख क्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःख क्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःख क्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःख क्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःख क्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःख क्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःख क्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःख क्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःख क्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःख क्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःख क्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःख क्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःख क्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःख क्षयकरो भव।